नमस्कार। प्रातः स्मरणीय परम पूज्य गुरु जी के चरणों में मैं नमन अर्पित करता हूँ। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का स्वागत करता हूँ। यदि आप मेरे चैनल पे पहली बार आए हैं तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यानों का आप श्रवण कर सकें, सुन सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को अधिक से अधिक आप शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। ग्रंथ का पंक्तिशः अध्ययन करें। धन्यवाद। स्वागतं सर्वे। साहित्यदर्पणस्य काव्यस्वरूपं साहित्यदर्पणकारेणोक्तं काव्यस्वरूपं तत्पूर्वं मम्मटाचार्यस्य काव्यलक्षणं तेन खण्डितम्। मम्मटाचार्यस्य काव्यलक्षणं किमस्ति तद् दृष्टमस्माभिः। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति। तत्र अदोषौ इति विशेषणं यदस्ति तत् यथा खण्डितं साहित्यदर्पणकारेण तत् वयं पश्यन्तः स्मः। तत्र अस्माभिः पद्यमपि दृष्टमस्ति। इदानीं किञ्चित् तस्यैव विषये अधिकं किमपि ज्ञेयमस्ति तदिदानीं पश्यामः। उद्देश्य विधेयभावः ह्यः दृष्टः अस्माभिः। तत्र पद्यस्य आरम्भे उद्देश्यवचनं पूर्वं विधेयं तदनन्तरम् इत्यस्य न्यायस्य विरुद्धतया पद्ये न्यक्कारो ह्ययमेव इति उक्तमस्ति। अयमेव न्यक्कारः इति भवेत् वस्तुतः। तथा उच्यते चेत् तत्र दोषः न भवति। तथैव अन्तेपि स्वर्गग्रामटिका विलुण्ठन व्रतोच्छूनैः किमेभिर्भुजैः इति अस्ति। अत्रापि उच्छूनत्वं नाम पुष्टमित्यर्थः। यत् शक्त्या पूरितमस्ति पुष्टमित्यर्थः। स्वर्गरूप ग्रामटिकायाः नाम क्षुद्रग्रामस्य विलुण्ठने विशेषेण नाशने यत् मम भुजाः इत्युक्ते भुजैः इति तत्र बहुवचनमस्ति खलु। यतोहि रावणस्य 20 भुजाः सन्ति, वयं जानीमः, दशाननः सः। सर्वैः अपि भुजैः स्वर्गग्रामटिकायाः नाशः कृतः। तेन पुष्टाः एते भुजाः। तेषां भुजानां वृथात्वम्, अतः उच्छूनत्वं पुनः भुजाः नाम भुजानाम् उच्छूनत्वम् इति स्वीकुर्मः। तत्तु उद्देश्यं भवति, वृथात्वं विधेयं भवति। तेन वृथा इति शब्दः तत्र समासे अन्तर्भूतः इति तु भवद्भिः ज्ञायते। यतोहि स्वर्गग्रामटिका, स्वर्गाख्या ग्रामटिका स्वर्गग्रामटिका, स्वर्गग्रामटिकायाः विशेषेण लुण्ठनं, विलुण्ठनं, विशेषेण लुण्ठनं, स्वर्गग्रामटिका विलुण्ठनं। तेन तादृशकार्येण उच्छूनाः नाम पुष्टाः एते मम भुजाः 20 संख्याकाः। परन्तु इदानीं कस्यचित् तापसस्य
निवारणेपि असमर्थाः जाताः इति तेषाम् उच्छूनानां भुजानां वृथात्वम्। परन्तु वृथा इति शब्दः कुत्र क्षिप्तः? समासे क्षिप्तः। समासमध्ये अस्ति इति हेतोः तस्य प्राधान्यं न सम्भवति। अतः वृथा इति शब्दः पृथगेव वक्तव्यः आसीत् इति अविमृष्टविधेयांश दोषः। किन्तु पूर्वम् आरम्भे यः अविमृष्टविधेयाविमर्शदोषः दृष्टः तदपि अत्र अन्वेति। नाम उद्देश्यवचनं पूर्वं विधेयं तदनन्तरम् इति यत् न्यायस्य विरुद्धम् उक्तमस्ति आरम्भे अन्वेति। कथं? व्रथोच्छूनैः किमेभिर्भुजैः इति अस्ति। व्रथोच्छूनैः उच्छूनत्वं यदि उद्देश्यं भवति तर्हि तदेव प्रथमम् आगच्छेत्। व्रथा इति शब्दः अनन्तरमेव आगच्छेत्। परन्तु व्रथा इति विधेयपदं पूर्वम् आगतम्, उच्छूनत्वम् अनन्तरमेव तत्र आगतमस्ति। अतः अत्रापि सोऽपि दोषः अत्र अन्वेति। एवं त्रिधा अविमृष्टविधेयांशदोषः अत्र वर्तते। अनेन किम् उक्तं साहित्यदर्पणकारेण? अस्य श्लोकस्य विधेयाविमर्शदोषदुष्टतया काव्यत्वं न स्यात्। यदि अदोषौ शब्दार्थौ काव्यम् इति काव्यलक्षणं स्वीक्रियते मम्मटाचार्योक्तदिशा, तर्हि इदं पद्यं काव्यं न स्यात्। कुतः? विधेयाविमर्शदोषदुष्टतया। विधेयाविमर्श इति दोषकारणात् इदं पद्यं दुष्टम्। अतः काव्यमिति स्वीकर्तुं न शक्यते इति अभिप्रायः। किन्तु ध्वनित्वेन उत्तमकाव्यता अस्य अङ्गीकृता। ध्वनिकाव्यम् एतत्। मया ह्यः ध्वनिकाव्यं नाम किमिति विवृतं। तादृशलक्षणानि ध्वनिकाव्यस्य सर्वाण्यपि लक्षणानि अत्र अन्वियन्ति। सर्वेषामपि निपातानाम्, उपसर्गाणां, पुनः वचनानां, बहुवचनस्यापि व्यञ्जकत्वं दृष्टं, भुजैः इति यदुक्तम्। एवम् इत्यादिरीत्या सर्वेषामपि व्यञ्जकत्वमस्ति। पुनः अन्ते रावणस्य निर्वेदभावः, विषादः, निर्वेदभावः व्यज्यते इति हेतोः भावध्वनिरपि अस्ति। एवं रीत्या ध्वनेः इदं पद्यम् उत्तमकाव्यत्वेन अङ्गीकृतमस्ति। सः किं वक्ष्यति? कुत्रचित् दोषः अस्ति, कुत्रचित् नास्ति। अतः यत्र दोषः अस्ति तत्र काव्यत्वं नास्ति। अन्यत्र नाम यत्र दोषः नास्ति तत्र काव्यत्वमस्ति इति यदि उच्यते तदपि सम्यक् न भवति। यतोहि उभयतापि एकत्र काव्यत्वम्, एकत्र अकाव्यत्वम्, एवम् उभयतापि आकृष्यमाणम् इदं काव्यम् इत्यपि वक्तुं न शक्यते, अकाव्यम् इत्यपि वक्तुं न शक्यते इति हेतोः तत्र तादृशविवेचनम् अथवा तादृशनिर्णयः न युज्यते। तर्हि अग्रे किं वदति? न च कञ्चिदेव अंशं काव्यस्य दूषयन्तः श्रुतिदुष्टादयो दोषाः, किं तर्हि सर्वमेव काव्यम्। इदानीं श्रुतिदुष्टादयः दोषाः इति तेन नाम्ना तत्र उल्लिखितमस्ति। ते कीदृशाः दोषाः भवन्ति? कञ्चिदेव अंशं काव्यस्य दूषयन्तः। काव्यस्य सम्पूर्णं भागं ते न दूषयन्ति, परन्तु कञ्चिदेव भागम् एकस्मिन् भागे भवन्ति, तमेव भागं दूषयन्ति। तर्हि तादृशाः दोषाः यदि भवन्ति तर्हि काव्यस्य अकाव्यत्वप्रयोजकाः भवन्ति वा इत्युक्ते न। तर्हि कीदृशदोषाः अकाव्यत्वप्रयोजकाः भवन्ति? सर्वमेव काव्यं ये दूषयन्ति दोषाः, ते एव दोषाः इति उच्यन्ते, अकाव्यत्वप्रयोजकाः भवन्ति। अत्र श्रुतिदुष्टम् इति किञ्चित् उक्तमस्ति तेन। तस्य स्वरूपं किञ्चित् पश्यामः। श्रुतिदुष्टं नाम, श्रुतिः नाम श्रवणं। तस्य यद् उद्वेगजनकं भवति तत्तु श्रुतिदुष्टं, श्रुतिकष्टम् इत्यपि वदन्ति। कर्णकठोरं कदा भवति?
यदि कर्कशवर्णाः प्रयुज्यन्ते तदा भवति। कर्कशवर्णाः के तर्हि? वर्गीयव्यञ्जनेषु कवर्ग चवर्ग तवर्ग एवं भवति खलु। तत्र वर्गीयव्यञ्जनेषु प्रथम द्वितीयवर्णौ कर्कशवर्णौ भवतः। क ख च छ त थ ट ठ प फ एवं रीत्या दश वर्णाः। पुनः अवर्गीयव्यञ्जनेषु र श ह्र स क्ष त्र इत्यादि वर्णाः एते कर्कश उच्यन्ते। एते वर्णाः न प्रयुज्यन्ते। श्रुतिकट्टु तादृश एव वर्णाः यदि बहुवारम् उच्यन्ते चेत् किञ्चित् श्रवणे उद्वेगः जायते। कदाचित् वयम् एवमपि कर्णयोः पिधानमपि कुर्मः, एवं श्रोतुं न शक्यते इत्यादिवत् कुर्मः। तदेव काव्ये यदि प्रयुज्यते, तादृशवर्णानां रचना यदि क्रियते काव्ये, तदापि श्रुतिकटु दोषः उत्पद्यते। एषः दोषः कथं भवति इति किञ्चित् पश्यामः। इदानीं रसेषु नवरसाः सन्ति। तेषु सर्वेषामपि रसानां स्वरूपम् एकरीत्या न भवति। शृङ्गार, हास्य, करुण, शान्त रसाः अत्यन्तं मृदु भवन्ति। हास्यं कदाचित् उभयत्रापि अन्वेति, परन्तु शृङ्गार, करुण, शान्तरसाः अत्यन्तं मृदुरसाः भवन्ति, अत्यन्तं कोमलरसाः भवन्ति। तेन तत्र कोमलवर्णाः एव प्रयोक्तव्याः इति काव्यशास्त्रे नियमः वर्तते। यदि तत्र तादृशरसेषु कर्कशवर्णाः दोषः भवति इति उच्यते। एकम् उदाहरणं वदिष्यामि। मंगल ग्रहापांग भंगी तरंगितैः आर्तार्थ्यं लभते कदा एकं पद्यमस्ति। अत्र अनंग मंगल ग्रहापांग भंगी तरंगितैः यद्यपि दीर्घसमासः वर्तते, तथापि अनंग मंगल ग्रहापांग इत्यादिषु ङकारः, गकारः, अकारः, न इत्यादि मृदुवर्णाः एव सन्ति। परन्तु द्वितीयपादे आलिङ्गितः स तन्वङ्ग्या कार्तार्थ्यं लभते कदा इति अस्ति। कार्तार्थ्यम् इति शब्दः तत्र प्रयुक्तः। तस्मिन् पदे ककारः, रकारः, तकारः, थकारः इत्येते कर्कशवर्णाः भवन्ति। केवलं यकार एव कोमलः वर्णः। अतः कर्कशवर्णानामेव बाहुल्यात् अत्र च शृङ्गाररसस्य प्रसक्तेः अत्र श्रुतिकटु दोषः भवति। कार्तार्थ्यम् इत्यस्मिन् पदे श्रुतिकटु दोषः वर्तते। एवं शृङ्गारे, करुणे, शान्तरसे श्रुतिकटु दोषस्य दोषत्वं सः अनित्यदोषः। इत्युक्ते एतेषु रसेषु एव दोषः भवति। अन्येषु वीर रौद्रादि रसेषु सः दोषः न भवति। तस्यापि एकम् उदाहरणं पश्यामः। नाम कर्कशवर्णाः यत्र प्रयुज्यन्ते वीर रौद्र भयानक बीभत्स इत्यादि रसेषु, तत्र तेषां दोषत्वं नास्ति। तत्र श्रुतिकटु अस्ति चेदपि सः गुण एव। पश्यन्तु, यदा द्रोणाचार्यस्य हननं सञ्जातं दृष्टद्युम्नेन, तदा कुपितः अश्वत्थामा एवं वदति, कृतमनुमतं दृष्टं वा यैरिदं गुरुपातकं मनुजपशुभिः निर्मर्यादैः भवद्भिरुदायुधैः नरकरिपुणा सार्धं तेषां सभीम किरीटिनाम् अयमहमस्रङ् मेधो मांसैः करोमि दिशां बलिम् इति वदति। तत्र कृतम् अनुमतं
कृ त पुनः पुनः तं दृष्टं षकारः वर्तते एवम् इत्यादि पद्यं पश्यन्ति चेत् भवन्तः एव ज्ञातुं शक्नुवन्ति कर्कशवर्णानां बाहुल्यमस्ति अत्र कः रसः वर्तते रौद्ररसः वर्तते अतः अत्र यद्यपि तत् श्रोतुं न शक्यते तथापि रौद्रादिरसानाम् अभिव्यञ्जनम् एतादृशकर्कशवर्णैः एव भवति इति हेतोः तादृशरसेषु अयं गुणः भवति न तु दोषः तथैव भवद्भिः एतत्तु प्रसिद्धं पद्यमपि अस्ति चञ्चद्भुजभ्रमितचण्डगदाभिघात सञ्चूर्णितोरुयुगलस्य सुयोधनस्य इत्यादि तत्रापि रौद्रः रसः तत्र चकारस्य पुनः भ्रमित इत्यत्र तकारस्य चकारस्य अभिघात इत्यत्र सञ्चूर्णित इत्यत्र सर्वत्र पश्यामः एवं वर्णानां रचना रसस्य उपकारिका भवति तेन तत्तद् रसानुगुणमेव तादृशवर्णाः प्रयुज्यन्ते रसानुसारमेव रसानुरोधेनैव तेषां दोषत्वम् अस्ति वा न वा इति द्रष्टव्यं भवति अत एव तेन उक्तं यत् कञ्चिदेव अंशं काव्यस्य दूषयन्तः श्रुतिदुष्टादयो दोषाः एवमेव अनित्यदोषाः इतोपि केचन भवन्ति परन्तु सर्वमेव काव्यं ये दूषयन्ति दोषाः ते एव काव्यदोषाः इति परिगण्यन्ते एवम् अग्रे उपसंहारं करोति उपसंहारः इत्युक्ते तर्हि अत्र दोषः अस्ति वा न वा अदोषौ इति यदुक्तं मम्मटाचार्यैः तत् समीचीनम् अस्ति वा न वा इत्यादि विचारं करोति काव्यात्मभूतस्य रसस्य अनपकर्षकत्वे काव्यात्मभूतः रसः विघ्नितः न भवति आस्वादे रसास्वादे विघ्नः न सञ्जायते तर्हि तेषां दोषत्वमपि नाङ्गीक्रियते यदि अङ्गीक्रियते तथा तर्हि किं भवति अन्यथा नित्यदोष अनित्यदोष व्यवस्थापि न स्यात् तर्हि नित्यदोषाः अनित्यदोषाः इति विभागः एव कर्तुं न शक्यते सर्वत्र सर्वेपि दोषाः इति नाम आनन्दवर्धनः अत्र अर्पणकारः श्रुतिदुष्टयो दोषाः अनित्याः शृङ्गारे शृङ्गारे शृङ्गाररसः एव यत्र मुख्यः रसः प्रधानः रसः तत्र श्रुतिदुष्टादयः दोषाः भवन्ति अत एव एते सर्वत्र दोषाः न भवन्ति इति कारणादेव एतेषां दोषाणाम् अनित्यत्वं न तु एते नित्यदोषाः अग्रे किं वक्ष्यति यदि अदोषौ शब्दार्थौ काव्यम् इति उच्यते तर्हि काव्यं प्रविरलविषयं सर्वमपि काव्यमिति वक्तुं न शक्यते यतोहि बहुत्र दोषाः दृश्यन्ते एव यत्र एकोऽपि दोषः नास्ति तादृश काव्यमेव न स्यात् विरलं स्यात् द्वित्राणि स्युः तादृशकाव्यानि काव्यप्रपञ्चः इति वक्तुं बहूनि काव्यानि यदि एवं अदोषौ शब्दार्थ अतएव काव्यं निर्विषयं वा भवेत् इति हेतोः तथा न वक्तव्यं कथं न वक्तव्यम् अदोषौ शब्दार्थौ काव्यम् इति न वक्तव्यम् इदानीम् अदोषौ शब्दार्थौ काव्यम् इति यदस्ति खलु तत्र
अदोषौ इत्यत्र नञ् वर्तते। न दोषः अदोषः इति तस्य व्युत्पत्तिः। नञः षट् प्रकाराः अङ्गीकृताः अर्थाः। तत्सादृश्यम्, अभावश्च, तदन्यत्वं, तदल्पता, अप्राशस्त्यं, विरोधश्च नञर्थाः षट् प्रकीर्तिताः इति अस्ति। तत्र एकैकमपि सोदाहरणं पश्यामः। तर्हि मम्मटोक्त अदोषौ इत्यत्र नञः कः अर्थः इति स्पष्टं भवति। तदा किं भवति, मम्मट प्रायः समीचीनो वा कारस्य मतं समीचीनं वा इति ज्ञातुं शक्यते। इदानीम् अनम्बुजं मुखं न अनम्बुजम्। अनम्बुजं मुखम् इत्यत्र नञः कः अर्थः? सादृश्यं। कुतः? एतन्मुखं मुखं कमलवत् वर्तते परन्तु कमलं न इत्यर्थः भवति। तत्र सादृश्यं नञः अर्थः भवति। द्वितीयं तु तदभावः। पटं न अपापं, पापं नास्ति इति अत्र अभावः एव नञः अर्थः भवति। तृतीयं तु तदन्यत्वम्। अन्यत्वं नाम एतत् तत् न, घटः पटो इत्यादि। पुनः तदल्पता। अल्पता नाम स्वल्पमेव इत्यर्थे नञ् प्रयुज्यते। उदाहरणार्थम् अनुदरा कन्या। पुनः अप्राशस्त्यम्। अप्राशस्त्ये तु अब्राह्मणो वार्धुषिकः इति प्रयोगः। अब्राह्मणः इत्यत्र कथं? न ब्राह्मणः अब्राह्मणः, एष आचारहीनः ब्राह्मणः इति उच्यते। अप्राशस्त्यं, प्राशस्त्यं नास्ति। प्राशस्त्यं कदा भवति? तस्य धर्मं यदि सम्यक् पालयति तदा प्राशस्त्यं भवति। परन्तु अप्राशस्त्यं। विरोधः। विरोधः कदा अर्थः भवति? असुरः इत्यत्र। सुराणां विरोधी असुरः। अधर्मः इत्यत्रापि तथैव। एवं रीत्या नञः षडर्थाः प्रकीर्तिताः उक्ताः सन्ति। तर्हि इदानीम् एतावत् पर्यन्तं विश्वनाथेन नञः अभावार्थः निराकृतः। सर्वथा निर्दुष्ट इति न संगच्छते इति उक्तं खलु। तेन सर्वथा दोषस्य अभावः न भवति काव्ये इति अभावार्थः इदानीं निरस्तः। इतोपि अनेके अर्थाः सन्ति खलु। तत् कुत्रापि तेषु कोऽपि अर्थः अत्र अन्वेति वा इति इदानीं वक्ष्यति। ननु ईषदर्थे, ईषत् अल्पं नाम अनुदरा कन्या इत्यत्र अस्ति खलु अल्पता। यदि ईषदर्थे नञः प्रयोगः इति वदेम वयं, तर्हि ईषद्दोषौ शब्दार्थौ काव्यम् इति वक्तव्यं भवति। शब्दार्थौ काव्यं यौ शब्दार्थौ ईषत् दोषयुक्तौ भवतः तत् काव्यम् इति उक्तं भवति। दोषयुक्त शब्दार्थयोः काव्यत्वम् इति अत्यन्तम् असङ्गतम्। किं भवति? निर्दोषयोः काव्यत्वं न स्यात्। सति संभवे ईषद्दोषौ इति चेत् एतदपि काव्यलक्षणे न वाच्यम्। अग्रे किं वक्ष्यति? सति संभवे कदाचित् अदोषौ काव्यम् अदोषौ शब्दार्थौ काव्यम् इत्येव वदेम। तथापि दोषाः भवन्ति, ईषदिव दोषाः भवन्त्येव इत्युक्ते सति संभवे ईषद्दोषौ इति चेत् कदाचित् ईषद्दोषौ भवतः तत्र अनलङ्कृति पुनः क्वापि इत्यादि अस्ति खलु। तत्र कदाचित् अनीप्सिताः अपि दोषाः कुत्रचित् भवेयुः। परन्तु काव्यलक्षणे तद् न वक्तव्यम्। अदोषौ शब्दार्थौ काव्यमिति काव्यलक्षणे न निवेशनीयम्। कुतः न निवेशनीयम्?
रत्नादिलक्षणे कीटानुवेदादिपरिहारवत् दोषाः कुत्र न भवन्ति, सर्वत्रापि दोषाः भवन्ति, मनुष्येपि दोषाः भवन्ति, परन्तु वर्तमानानां गुणानां गौरवं देयम्। ये दोषाः भवन्ति ते अवश्यं निराकरणीयाः एव। एकं रत्नमस्ति इति चिन्तयन्तु, तद् रत्नं कीटेन अनुविद्धं, नाम किञ्चित् दष्टं, तर्हि रत्नस्य रत्नत्वमेव गच्छति वा? रत्नं तद् रत्नम् इति वक्तुम् अयोग्यं भवति वा कीटेन विद्धमिति हेतोः? न, रत्नं तु रत्नमेव, तस्य मौल्यं तु तस्य अस्ति एव। तथैव अत्रापि रत्नादिलक्षणकरणे यथा कीटानुवेदादिपरिहारवत् किञ्चित् कीटानुविद्धं रत्नम् इति वक्तुं शक्यते वा? कीटानुवेदः भवत्येव रत्नेषु, परन्तु तदेव रत्नस्य लक्षणे निवेशयितुं शक्यते वा? न। अतएव अत्रापि काव्ये दोषाः भवन्ति, न भवन्ति इति न, सर्वथा निर्दुष्टकाव्यं तु न भवत्येव। तथापि अदोषौ इति लक्षणे न निवेशनीयम्। कुतः न निवेशनीयम् इति साहित्यदर्पणकारस्य अभिप्रायः वर्तते? यतोहि तत् न सङ्गच्छते। सर्वथा निर्दुष्टम् इत्यपि वक्तुं न शक्यते, ईषद्दोषयुक्तम् इत्यपि वक्तुं न शक्यते इति हेतोः तत्र न निवेशनीयम्। न हि कीटानुवेदादयः रत्नस्य रत्नत्वं व्याहन्तुमीशाः। कीटेन अनुविद्धम् इति हेतोः रत्नस्य रत्नत्वं न विनश्यति। एतद् रत्नमेव न इति वक्तुं कदापि न शक्यते। किन्तु उपादेयता तारतम्यमेव कर्तुम्, उपादेयता तारतम्यं नाम यद् रत्नं कीटेन न अनुविद्धं तद् रत्नम् उत्तमम्, कीटेन यत् रत्नम् अनुविद्धं तद् रत्नं किञ्चित् न्यूनमूल्यम् इति वक्तुं शक्यते, तावदेव। परन्तु रत्नत्वं न विनश्यति। तथैव काव्येपि यत् चेदपि रसास्वादे भङ्गः न भवति, यत्र प्राधान्ये दोषैः तादृशं काव्यम् उत्तमं काव्यम्। यत्र दोषानां परन्तु किञ्चिदेव आनन्दं तु ददाति, तद् मध्यमम् अधमं वा काव्यम् इत्यादि तारतम्यमेव भवेत्। उपादेयता तारतम्यम्, एतत् श्रेष्ठं कारणं भवेत्। परन्तु काव्यस्य काव्यत्वमेव हीयते इति नास्ति। तद्वत् अत्र श्रुतिदुष्टादयोऽपि काव्यस्य दुष्टादयः दोषाः वर्तन्ते, तत् काव्यमेव न इति वक्तुं न शक्यते। उक्तं च कीटानुविद्धरत्नादि साधारण्येन काव्यता दुष्टेष्वपि मता यत्र रसाद्यनुगमः स्फुटः। काव्यता केन समाना भवति? कीटानुविद्धरत्नादि साधारण्येन, साधारण्यं नाम उभयसाधारणं, तत् समानमेव, तद्वदेव। कीटानुविद्धमपि रत्नं रत्नत्वयुक्तं यथा भवति, रत्नमेव यथा न भवति, तथैव श्रुतिकटु इत्यादि दोषैः युक्तमपि काव्यं काव्यत्वं विन्दति, काव्यत्वं न हीयते, न विनश्यति। दुष्टेष्वपि, काव्येषु दुष्टेषु अपि यत्र रसादि अनुगमः स्फुटः, रसः काव्यस्य आत्मा इत्युक्तम्, आत्मरूपः रसः यत्र स्फुटः वर्तते, स्फुटः वर्तते इत्युक्ते काव्यस्य पठितारः ये भवन्ति सहृदयाः, तेषां कृते आनन्दं दातुं शक्नोति। पुनः काव्यस्य परमं प्रयोजनमपि तदेव खलु, रसास्वाद एव काव्यस्य परमं प्रयोजनम्। अत एव मम्मटाचार्येण तदुक्तं रसास्वादनसमुद्भूतं विगलितवेद्यान्तरमानन्दम् इति। तादृश आनन्दं दातुं यदि शक्नोति तदा काव्यस्य काव्यत्वं भवत्येव। रसादि अनुगमः यत्र स्फुटः भवति तत्र दुष्टेषु अपि काव्यता न नश्यति इति निर्णयः देयः।
अत्र वस्तुतः साहित्यदर्पणकारस्य मतं किमस्ति? दोषाः काव्ये सर्वथा न भवन्ति इति सः न वदति। दोषाः भवन्ति, परन्तु अदोषः इति काव्यलक्षणे यदि उच्यते तर्हि तस्य स्वरूपं नाम कीदृशम् अदोषत्वं शब्दार्थयोः इति वक्तुं न शक्यते इति हेतोः काव्यलक्षणे तद् न निवेशनीयम् इत्येव अस्य अभिप्रायः वर्तते। इदानीं तर्हि मम्मटाचार्यस्य अभिप्रायः कः इति किञ्चित् पश्यामः। दोषस्य स्वरूपं यदि वयं पश्यामः तदा कश्चन अंशः स्पष्टः भवति। दोषः इत्युक्ते दोषसामान्यलक्षणमपि एकत्र भवति, दोषविशेषलक्षणमपि एकत्र भवति। विशेषलक्षणं नाम इदानीं श्रुतिकटो दोषस्य अन्यद् लक्षणं, च्युतसंस्कृतिदोषस्य अन्यद् लक्षणम्, अविमृष्टविधेयांशदोषस्य अन्यद् लक्षणम्, अन्यान्यद् लक्षणं यद् भवति दोषाणां तत् सर्वमपि लक्षणं विशेषलक्षणं भवति। परन्तु सर्वेषामपि दोषाणाम् उपरि एकं लक्षणं भवति खलु, तत् सामान्यं लक्षणं। तर्हि दोषस्य सामान्यं लक्षणं किं? रसविघातकत्वं। रसविघातकत्वमेव दोषस्य सामान्यलक्षणम् इत्युक्ते सर्वेषु दोषेषु तद् लक्षणम् अन्वेति चेदेव दोषत्वम्। इदानीं श्रुतिकटु इति दोषः अस्ति। कुत्र दोषः भवति? शृङ्गार शान्त करुणरसेषु दोषः भवति इति उक्तं मया। इत्यस्य कोऽर्थः? तत्र श्रुतिकटुदोषस्य विशेषलक्षणमपि अन्वेति, रसविघातकत्वरूप सामान्यलक्षणमपि अन्वेति दोषस्य, अतः तत्र दोषत्वम्। परन्तु वीररौद्र बीभत्स भयानकरसेषु श्रुतिकटुदोषस्य विशेषलक्षणमेव अन्वेति, परन्तु रसभङ्गः न भवति इति हेतोः रसविघातकत्वरूप सामान्यलक्षणं न अन्वेति। एतादृशम् अदुष्टत्वं मम्मटाचार्येण विवक्षितम्। इदानीं कालिदासमहाकविं जानन्ति भवन्तः सर्वे। कविचक्रवर्ती इति प्रसिद्धः सः। तर्हि तस्य काव्यस्य विशेषः कः इत्युक्ते रसास्वादः एव। रसकाव्यानि उत्तमकाव्यानि तेन विरचितानि इत्येव तादृशी प्रशस्तिः तेन लब्धा। तर्हि कालिदासस्य काव्येषु दोषाः न सन्ति वा इति प्रश्नः भवति। आलङ्कारिकाः, मम्मटाचार्यः, पुनः साहित्यदर्पणकारः कालिदासस्य अभिज्ञानशाकुन्तलनाटकादपि दोषस्य उदाहरणं स्वीकृतवन्तः, रघुवंशकाव्यादपि स्वीकृतवन्तः, कुमारसम्भवकाव्यादपि स्वीकृतवन्तः। तस्यापि सर्वेषु काव्येषु दोषाः सन्ति। तत्र एकम् अहम् उदाहरणत्वेन विधेयाविमर्शदोषः दृष्टः खलु, तस्यैव एकम् उदाहरणं कालिदासस्य काव्ये वदिष्यामि। कुमारसम्भव महाकाव्ये पञ्चमसर्गे यदा पार्वती तपसि वेशधारी शिवः आगतः, सः शिवं परमेश्वरम् अत्यन्तम् अवाच्य शब्दैः निन्दति। यतोहि पार्वत्याः मनोभावस्य परीक्षणं तेन करणीयमस्ति इति हेतोः। तदा सः वदति शिवं प्रति, पाक्षमलक्ष्य जन्मता दिगंबरत्वेन निवेदितं वसु। अत्र अलक्ष्य जन्मता इति यदस्ति तत्र दोषः अस्ति इति मम्मटाचार्येणैव उक्तम्। कथमत्र दोषः वर्तते? अलक्ष्य जन्मता। जन्म इत्येतदत्र उद्देश्यम्, अलक्ष्यत्वं विधेयम्। द्विधापि अयं दोषः अस्ति अत्र। तत्र अलक्ष्यत्वम्, अलक्ष्यम् इति पदं विधेयपदं पूर्वं प्रयुक्तम्, जन्मता इति जन्मपदं तु अनन्तरं प्रयुक्तम् इति उद्देश्यवचनं पूर्वं विधेयं तदनन्तरम् इत्येष दोषः अपि, नाम तस्य न्यायस्य अतिक्रमणरूपदोषोऽपि अत्र अस्ति। पुनः अलक्ष्यत्वं यदि विधेयं
तर्हि सः समासे अन्तर्भूतः न भवेत् खलु, परन्तु अत्र अलक्ष्यजन्मता इति अलक्ष्यत्वं समासे अन्तर्भूतम्। तद्दृष्ट्यापि अत्र अविमृष्टविधेयांशदोषः वर्तते। किन्तु एतादृशदोषाः यद्यपि कालिदासस्य काव्येषु अनेकत्र दृश्यन्ते, बहुत्र इति वक्तुं न शक्यते, अनेकत्र दृश्यन्ते, तथापि कालिदासस्य काव्येषु कुत्रापि रसभङ्गः न भवति इत्यस्य कः अर्थः? केवलं दोषस्य विशेषलक्षणानि एव अन्वियन्ति कालिदासस्य काव्येषु। दोषसामान्यलक्षणं यदस्ति रसविघातकत्वरूपलक्षणं तत् कुत्रापि न अन्वेति। इदानीं वयं वर्षाकाले नद्यां प्रवाहं पश्यामः। प्रवाहः रुद्ररमणीयः भवति, भयङ्करमपि भवति, रमणीयमपि भवति द्रष्टुं। तत् पश्यन्तः वयं केवलं तस्य रमणीयतामेव, प्रवाहस्य रमणीयतामेव पश्यामः। वस्तुतः किं भवति? प्रवाहस्तु केवलं जलस्यैव न भवति, तस्मिन् प्रवाहे किं किं न भवति। वृक्षाणां पर्णानि भवन्ति, कदाचित् वृक्षाणां काण्डमेव तत्र आगच्छति, अवकरिकाः भवन्ति, कल्मषं भवति, सर्वमपि भवति, तथापि प्रवाहः रमणीयः। तथैव अत्रापि काव्येषु, कालिदासस्य काव्येषु रसप्रवाहः तथा भवति, तस्मिन् रसप्रवाहे दोषाः न दृश्यन्त एव। अत एव कालिदासस्य काव्येषु रसभङ्गः न जायते कुत्रापि। एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेषु विवाङ्कः इतिवत् दोषाः न दृश्यन्त एव। एतादृशम् अदुष्टत्वमेव मम्मटाचार्येण विवक्षितम्। इदानीं तर्हि साहित्यदर्पणकारस्य मतं समीचीनं वा असमीचीनं वा इति अस्माभिः चिन्तनीयं भवति। अत्र अन्यदपि एकः विषयं वदिष्यामि यत् न केवलं मया एतत् कालिदासस्य काव्येषु यत् रसभङ्गः न भवति इत्यत्र तस्य टीकाकाराः अपि तद्वदन्ति। मम्मटाचार्येण किमर्थमिदं दोषत्वेन उक्तमिति न जानीमः वयं। वस्तुतः विचारिते सति अत्र दोषः नास्ति इति। तत्र एकं तु सारबोधिनी इति काचित् टीका वर्तते काव्यप्रकाशस्य। सः लिखति, वस्तुतस्तु त्रिलोचने जन्मनः अपि असिद्धतया, त्रिलोचनः शिवः, तस्य जन्मनः अपि असिद्धतया, सः जातः इत्यपि नास्ति, अनादिकालादपि सः अस्ति, जन्म नास्ति, अन्त्यमपि नास्ति, तस्य जन्मनः अपि असिद्धतया विशिष्टस्य अलक्षितजन्मनः विधेयतया, अलक्षितजन्म एव विधेयम् अत्र इति स्वीकरणीयम्। उद्देश्यम् अलक्ष्यत्वम् इति विधेयम् इति न स्वीकरणीयं तस्य मते। किमिति स्वीकरणीयम्? अलक्षितजन्मनः जन्म एव तत्र विधेयम्, तत्र दोषः न भवति। अलक्षित इत्यस्य विशेषणस्य पूर्वोपादानम् उचितमेव इति रचितः पाठः समीचीनः इति तेन टीका लिखिता। एवं कालिदासस्य अस्मिन् पद्ये दोषः अस्ति इति यत् मम्मटाचार्येण उक्तमस्ति तत् एवं निरस्तं टीकाकारेण। अतः अस्माभिः एवमेव चिन्तनीयं यत् एष दोषः एवं रीत्या प्रयोगेण जायते इति दर्शयितुमेव मम्मटाचार्यादिभिः एतादृश उदाहरणानि दीयन्ते। सामान्यजनानां दोषस्तु किञ्चित् तावत् लोकः न पश्यति सामान्यजनानां, परन्तु विशिष्टजनानां दोषं पश्यन्नेव भवति लोकः। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः इति अस्ति खलु गीतायां। तथैव इदानीम् अतः कालिदाससदृशमहाकवेः काव्येषु एतादृशदोषाः यदि दर्श्यन्ते तर्हि झटित्येव दोषस्य स्वरूपं ग्रहीतुं शक्नुवन्ति इति हेतोः तादृशदोषाः तत्र प्रदर्श्यन्ते। वस्तुतः मम्मटाचार्यः अपि जानात्येव, यतोहि अदोष इति यः उक्तवान् सः तस्य अभिप्रायं तु स्वकीय अभिप्रायमेव तत्र उक्तवान्, तेन अत्र दोषः नास्ति इति सोऽपि जानाति,
केवलम् एवम् अयं दोषः एवं सम्भवति इति वक्तुमेव सः इच्छति इति अन्तरार्थः अत्र। एवं रीत्या यत्र दोषः भवति तत्र काव्यत्वं गच्छति, काव्यत्वं नश्यति इति वक्तुं न शक्यते। पश्यन्तु भवन्तः, एतत्तु दर्पणकारस्य निन्दा तु न क्रियते, किन्तु एतत्तु वक्तव्यमेव भवति यत् मम्मटाचार्यस्य काव्यलक्षणे वर्तमानम् अदोषौ इत्येतत् विशेषणं तस्य अभिप्रायः कः इत्येतत् प्रायः साहित्यदर्पणकारः सम्यक्तया न अवगतवान्। अत एव अदोषौ इति न वक्तव्यम् इति तेन उक्तम्। किन्तु मम्मटाचार्यस्य अभिप्रायः अयमेव वर्तते, काव्ये वर्तमानौ शब्दार्थौ अदोषौ भवेताम्। अदोषौ कथं भवेताम्? दोषेषु सत्सु अपि यथा ते दोषाः रसास्वादे विघ्नं न कुर्युः। यदि विघ्नं न कुर्युः तर्हि ते न सन्ति इत्येव परिगण्यते। अतः अदोषौ इति शब्दस्य तत्र निवेशः समीचीन एव इति वक्तव्यं भवति। तर्हि इदानीम् अदोषौ इत्यत्र न दोषः अदोषः इति अस्ति खलु, तत्र अदोषः इत्यत्र नयः कः अर्थः सञ्जातः? इदानीम् अभावार्थः एव सञ्जातः। कुतः इति चेत् वर्तमानोऽपि दोषः यदि रसास्वादे विघ्नं न उत्पादयति करः भवति, नाम किञ्चिदपि कार्यं न करोति, ते सन्ति तावदेव, परन्तु रसविघातकत्वं न सम्पादयन्ति इति दोषाणाम् अभावार्थ एव तत्र स्वीकरणीयः। केचन अल्पार्थकत्वमपि स्वीकुर्वन्ति, तेषां मतम् एवमस्ति यत् तत्र अस्माभिः दृष्टं खलु अनुदरा कन्या इति। अनुदरा इत्युक्ते यस्याः नास्ति उदरम् इति यदि वयं वदेम तर्हि तत्तु अनुचितं भवति। तेन किं करणीयम्? अल्पम् उदरं, नाम यथा सौन्दर्यस्य हानिं सम्पादयति बृहत् उदरं तथा नास्ति इत्यर्थः। तेन उदरं नास्ति इति अर्थः न भवति, अस्ति चेदपि न दृश्यते। न दृश्यते इत्यस्य किं तात्पर्यं? सौन्दर्यस्य विघातं न करोति। तद्वदेव अत्रापि दोषाः सन्ति चेदपि विघ्नविघातं न कुर्वन्ति इति अल्पार्थकत्वमपि सङ्गच्छते इति केचन वदन्ति। तदपेक्षया सन्तोपि अकिञ्चित्कराः भवन्ति, अतः न सन्ति इत्येव परिगणनं भवति इति अभावार्थ एव स्वीकरणीयः इति बहूनां मतमस्ति। अस्माभिः मम्मटाचार्योक्त काव्यलक्षणे अदोषौ इति यदुक्तं विशेषणं, तस्य विशेषणस्य अनौचित्यं यत् प्रतिपादितं साहित्यदर्पणकारेण, तादृश अनौचित्यम् अदोषौ इत्यस्मिन् शब्दे अस्ति वा न वा इत्येतत् अस्माभिः इदानीं द्रष्टम्। अत्रापि एवमेव निर्णयः वक्तव्यः भवति यत् केचन विश्वनाथस्य मतम् अनुसरन्ति, अदोषौ इति न वक्तव्यं काव्यप्रकाशकारेण इत्येव अभिप्रयन्ति, किन्तु केचन मम्मटाचार्यस्य अभिप्रायम् अनुगच्छन्ति। अतः तेषां तत्र अभिप्रायः तेषामेव भवति। तेषाम् अभिप्रायानुसारं कुत्र दोषः वर्तते इति तैः एव निश्चयः एवं करणीयः। सगुणौ इति विशेषणं वर्तते। सगुणौ इत्यत्र शब्दार्थौ इति अन्वयः करणीयः भवति, परन्तु सगुणत्वविशेषणमपि अनुपपन्नम् इति एष साहित्यदर्पणकारः वदति। शब्दार्थयोः सगुणत्वविशेषणम् अनुपपन्नं न उपपद्यते, युक्तं न भवति। गुणानां रसैकधर्मत्वस्य ये रसस्यांगिनो धर्माः शौर्यादय इवात्मनः इत्यादिना तेनैव प्रतिपादितत्वात्, तेनैव नाम मम्मटाचार्येण एव किमिति उक्तम्? ये रसस्यांगिनो धर्माः शौर्यादय इवात्मनः इति पूर्वमपि ह्यः मया उक्तम्, एषा कारिका मया उक्ता।
रसस्याङ्गिनो धर्माः, अङ्गिनः रसस्य धर्माः, अङ्गी नाम प्रधानः इत्यर्थः, आत्मा, काव्यस्य अङ्गी भवति रसः, तस्य धर्माः भवन्ति शौर्यादयः, आत्मनः धर्माः यथा भवन्ति तथा एते माधुर्यादयः गुणाः, तेनैव एतत् प्रतिपादितं। तर्हि रसस्य धर्माः भवन्ति गुणाः इति उक्तम्। तर्हि शब्दार्थौ सगुणौ इत्युक्ते गुणाः शब्दार्थयोः तत्र धर्माः इति उक्तं भवति, तेन स्वविरोधः एव, स्वोक्तेः एव विरोधः भवति। मम्मटाचार्येण एवमपि उक्तं सगुणौ शब्दार्थौ इति, शब्दार्थयोः धर्मत्वेनापि गुणाः उक्ताः, ये रसस्याङ्गिनो धर्माः इति उक्त्वा रसधर्मत्वेनापि गुणाः उक्ताः, स्वोक्तिविरोधः। तेन किं मतं समीचीनम्? एकमेव, द्वयमपि एकेनैव उक्तम्। अत एव एष विश्वनाथः वदति रसाभिव्यञ्जकत्वेन उपचारतः उपपद्यते इति चेत् तथापि अयुक्तम्। तत्र मम्मटाचार्येण तथैव उक्तमस्ति, प्राधान्येन रसधर्माः, परन्तु शौर्यादयः यद्यपि आत्मनः धर्माः, तथापि ते यथा शरीरेणैव अभिव्यञ्जिताः भवन्ति, शरीरमाध्यमेनैव, तथैव रसे वर्तमानाः अपि गुणाः शब्दार्थरूपकाव्यशरीरद्वारा अभिव्यञ्जिताः भवन्ति इति हेतोः गौणरूपेण शब्दार्थयोः धर्मः इत्यपि वक्तुं शक्यते। वक्तव्यमेव, नो चेत् न सङ्गच्छते। परन्तु एतदपि विश्वनाथः न अङ्गीकरोति। उपचारतः गौणरूपेण शब्दार्थयोः अपि अन्वयं प्राप्नोति गुणः इत्येतत् न अङ्गीकरोति। कुतः? तथापि अयुक्तम्। तयोः काव्यस्वरूपेण अभिमतयोः शब्दार्थयोः रसः अस्ति न वा इति कश्चन विकल्पः भवति। काव्यस्वरूपेण अभिमतयोः शब्दार्थयोः, शब्दार्थौ तत् इति उक्तं खलु, नाम शब्दार्थौ काव्यम् इत्युक्तं। तेन काव्यस्वरूपं किं सञ्जातं? शब्दार्थौ इति काव्यस्वरूपं सञ्जातम्। एवं काव्यस्वरूपेण अभिमतयोः, अङ्गीकृतयोः, इष्टयोः शब्दार्थयोः रसः अस्ति न वा, तयोर्मध्ये रसः वर्तते वा न वा। नास्ति इति यदि उच्यते, नास्ति चेत् गुणवत्वमपि नास्ति, तर्हि सगुणौ शब्दार्थौ इत्येतदपि न युज्यते। कुतः? रसस्य धर्माः खलु ते। अतः गुणानां तदन्वयव्यतिरेक अनुविधायित्वात्, गुणानां तदन्वयव्यतिरेक, तत् नाम रसः इत्यर्थः। अन्वयव्यतिरेकानु विधायित्वात्, अन्वयव्यतिरेकः नाम तत्सत्त्वे तत्सत्त्वमिति अन्वयव्याप्तिः इति उच्यते। तदभावे तदभावः इति व्यतिरेकव्याप्तिः। रसः अस्ति चेत् गुणोऽपि अस्ति, रसः नास्ति चेत् गुणोऽपि नास्ति। एवम् अन्वयव्यतिरेकेण रसगुणयोः सम्बन्धः वर्तते। एवमेव सगुणौ इत्यस्मिन् विशेषणे इतोपि बहवः विचाराः विश्वनाथेन कृताः सन्ति। तत्र तु दीर्घ चर्चा प्रवर्तते। तत् वयम् अग्रिमसप्ताहे